आशां विहाय परिहृत्य परस्य निन्दां पापे रतिं च सुनिवार्य मनः समाधौ आदाय हृत्कमल मध्य गतं परेशं वाराणसी पुरपतिं भज विश्वनाथम्। सुगुणोपासकाः कल्याणमार्गे रताः प्रियदर्शकाः, वार्तावली श्रृङ्खलायां नवीनम् अङ्कम् आदाय पुनः उपस्थिताः वयं। स्वीकुर्वन्तु गवीशस्य प्रणामाञ्जलिम्। परोपकाररताः साधुत्वयुताश्च प्रियप्रेक्षकाः, गवीशेन सह अद्य भवतां सान्निध्येन हर्षिता अहं दीप्तिः अपि स्वाभिवादनं समर्पयामि सर्वेभ्यः। दर्शकाः, सुविचारितैः सुभाषितैः एव जनाः सदैव प्रेरिताः भवन्ति इति अत्र न संशयः। अपि च सूक्तिवैविध्येन तु सुसज्जिताः एव अस्माकं संस्कृता भाषा। सर्वथा सत्यं। संस्कृतवाङ्मये न स्यात् कश्चनपि विषयः यम् आधृत्य वयं ज्ञानपूरितं किमपि सूक्तिसौरभं न प्राप्नुमः। एतस्य एव पुष्टिं करोति अद्यतनं सुभाषितम्। आपत्सु किं विषादेन सम्पत्तौ विस्मयेन किं भवितव्यं भवत्येव कर्मणामीश निश्चया। आपदाओं के आने पर विषाद करने से और धन संपत्ति प्राप्त होने पर हर्ष एवं आश्चर्य करने से क्या लाभ? वस्तुतः जिस तरह के कर्म किए जाते हैं उनके अनुसार ही जो होना होता है वो अवश्य ही घटित होता है। To feel sorrow in times of difficulty and joy in times of abundance is meaningless. Indeed, whatever we get is according to our deeds, and no power on earth can change the outcome. सर्वादौ एव सुभाषितप्रस्तुत्या अस्माकं ज्ञानेन्द्रियाणि प्रकाशितानि भवन्ति। तत्प्रकाशेन च पूर्णतः प्रकाशितः भवति वार्तावल्याः सम्पूर्णः अङ्कः। गवीश, सर्वविध चरित समूह रूपे जगति घटिताभिः विविध घटनाभिः अपि अस्माकं अवबोधनं भवति एव। आम्, अतएव जगति किं किं चलति इत्यस्य पूर्णपरिचायकः भवति अस्माकं केन्द्रज प्रभागान्तर्गतः प्रवाही वार्तोपप्रभागः। भूटानदेशेन प्रधानमन्त्रिणे नरेन्द्रमोदिने स्वीय सर्वोच्च नागरिक सम्मानेन सम्मानयितुं घोषणा कृता। प्रधानमन्त्रिणे मोदिने भूटानदेशेन एषः पुरस्कारः मित्रतायै परस्परसहयोगाय च प्रदत्तः। भूटाननरेशः उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदी एतेषु वर्षेषु निस्वार्थभावनया मैत्रीं निभालितवान्। प्रधानमन्त्री नरेन्द्रमोदी वाराणस्यां 339 कोटिरूप्यकैः निर्मितस्य श्रीकाशी विश्वनाथधाम्नः विस्तारस्य प्रथमचरणस्तरीयं लोकार्पणं विहितवान्। परियोजनान्तर्गतं श्रीकाशी विश्वनाथमन्दिरं परितः नवनिर्माणं, मन्दिरात् गङ्गाघट्टं यावत् साक्षात् मार्गस्य पुनर्निर्माणं च विहितमस्ति। देशः विजयावसरस्य 50 वर्षपूर्तिमुपलक्ष्य स्वर्णजयन्तीम् आचरति। प्रधानमन्त्री नरेन्द्रमोदी राष्ट्रिययुद्धस्मारके अनुष्ठिते श्रद्धाञ्जलि स्वागतसमारोहे भागग्रहणं कृतवान्। दिवङ्गतानां वीराणाम् अदम्य साहसं, वीरतां, हौतात्म्यं च सबलं संस्मृत्य प्रधानमन्त्री तत्र राष्ट्रिययुद्धस्मारके चतस्रः अग्निशलाकाः अपि प्रज्वालितवान्। राष्ट्रपतिः रामनाथ कोविन्दः बाङ्ग्लादेशस्य स्वतन्त्रतायाः स्वर्णजयन्त्यवसरे ढाकानगरे सैन्यसञ्चालनाय विनिर्धारिते राष्ट्रिय प्राङ्गणे आयोजिते विजयदिवसावसरीये कार्यक्रमे मुख्यातिथिरूपेण सम्मिलितः अभवत्। राष्ट्रपतिः कोविन्दः बाङ्ग्लादेशस्य संसदि मुजीब बोरशो इति समारोहे अपि आत्मानमुपस्थाप्य बाङ्ग्लादेशेन सह प्रगाढमित्रतायै कारणभूतां साम्प्रतिकीं सौहार्दपूर्णस्थितिं निरूपितवान्। भाजपादलस्य राष्ट्रियाध्यक्षस्य जेपी नड्डा वर्यस्य नेतृत्वे भाजपादलद्वारा शासितानां नवसङ्ख्याकानां राज्यानां मुख्यमन्त्रिभिः उपमुख्यमन्त्रिभिः च अयोध्यायां पूजार्चनं विहितं, सहैव राममन्दिरनिर्माणस्य कार्याणां निरीक्षणमपि कृतम्। अस्मिन् अवसरे जेपी नड्डा उक्तवान् यत् प्रभु राममन्दिरदर्शनं कोटिकोटिसनातनधर्मिणाम् आस्थायाः केन्द्रमस्ति।
यूनेस्को इत्येतद्द्वारा जगति प्रसिद्धा कोलकातायाः दुर्गापूजा मानवतायाः अमूर्त सांस्कृतिकधरोहरस्य प्रतिनिधिसूच्यां स्वीकृता। एतेन स्वीकरणपरेण उद्घोषणेन दुर्गापूजायाः दिव्यता जगति इतोपि प्रसृता भविष्यति। प्रधानमन्त्री एतं विशेषं प्रसङ्गमभिलक्ष्य उक्तवान् यत् प्रत्येकभारतीयाय एष प्रसन्नतायाः गौरववर्धनस्य च विषयः अस्ति। तमिळनाडोः कुन्नूरे विमानदुर्घटनायां व्रणितः कैप्टन वरुणसिंहः निधनमुपगतः। वरुणसिंहस्य उत्तमोपचारार्थं तमिळनाडोः वेलिङ्ग्टनात् बेङ्गलूरुस्थं कमान चिकित्सालयं प्रति तदीयं प्रेषणं जातं, परं तस्य स्थितिः अत्यन्तगभीरा आसीत्। चण्डीगढस्य 21-वर्षदेशीया हरनाज सन्धुः अभवत् ब्रह्माण्डसुन्दरी। इस्रायेलस्य इलियट नगरे आयोजितायां 7तमीं मिस यूनिवर्स समुद्घोषसम्बद्धायां प्रतियोगितायां हरनाज सन्धुः विशिष्टाम् उपलब्धिम् अर्जितवती। भारतम् 21 वर्षेभ्यः परम् एताम् उपलब्धिम् अर्जितवत् इति विशेषः। प्रवाह प्रसारिताः वार्ताः तु संयोजयन्ति बहून् भावान् सांसारिकैः सुकृत्यैः सहैव। दीप्ते, विशेषतया तु मम अवधानमस्ति अनतिचिरम् एव अनुष्ठिते काशीनगरी कार्यक्रमे। शिवनगर्यां हि सर्वम् अनुष्ठानं भवति कल्याणमयम् एव। सत्यम्। अधुना मया स्मर्यते एकः श्लोकः, काश्यां हि काशते काशी, काशी सर्वप्रकाशिका, सा काशी विदिता येन तेन प्राप्ता हि काशिका। कियत् सौन्दर्येण सह रचितः एषः श्लोकः। प्रियदर्शकाः, इतोपि अधिकां रमणीयताम् अनुभवितुं प्रस्तूयते अत्र काशीनगरीम् अधिकृत्य विशिष्टं वृत्तम्। वाराणसी साक्षात् धर्मार्थ काम मोक्षाणां पुण्यमयी स्थली, यत्र राराज्यते सनातन संस्कृतिमयी काशी। गंगायाः सुरम्ये पावन तटे काशी वस्तुतः आदिशिवस्य अस्ति वैभवशालिनी अनादिकालात् अवस्थिता सौभाग्यप्रदायिनी नगरी। सनातन भारतवर्षे असंख्याकानां वैदेशिकानाम् आक्रमणम् आधिपत्यञ्च काश्याः महत्त्वध्वंसने न कदापि आप्तवत् साफल्यम्। वस्तुतः एषा काशी दिव्यचेतनायुता, अखण्डा, पूर्णा, शाश्वती महीयते पृथिव्याम् अस्याम् आत्मतत्त्वप्रकाशनाय लोककल्याणाय च। श्री विश्वनाथस्य त्रिशूले संस्थिता काशी वस्तुतः सनातन धर्म मूला। प्रलयानन्तरम् अपि विद्योतते एषा नव्या दिव्या भव्या काशी। सद्यः एव यशस्विना वाराणसी सांसदेन प्रधानमन्त्रिणा च श्री नरेन्द्र मोदिना विहितं जीर्णोद्धारीकरणं सौन्दर्यीकरणं च श्री काशी विश्वनाथ धाम ज्योतिर्लिङ्गस्य परमशैवेन अनेन सर्वादौ श्रीकालभैरवस्य कृतं भव्यं दर्शनम्। गंगायाम् अनुष्ठितं स्नानम्। ॐ नमः शिवाय। संध्योपासन कर्म च तदनु कलशे संस्थापितेन गाङ्गजलेन विहितः रुद्राभिषेकः सदा शिवस्य श्री काशी विश्वनाथस्य। ॐ नमः शिवाय। भव्यस्य श्री काशी विश्वनाथ धाम मंदिरस्य परिसर क्षेत्रं यत् आसीत् पूर्वं 300 वर्गफीटमितं सीमितं तत् प्रधानमन्त्रिणः सत्प्रयासेन
विवर्ध्य 5,00,000 वर्गफीटमितं कृतम् अस्ति विस्तृतम्। यत्र आबालवृद्धाः दिव्याङ्गजनाश्च सारल्येन विस्तृतेषु सौविध्यमयमार्गेषु परिव्रजन्तः अस्य सुरम्यस्य दिव्यधाम्नः दर्शनार्थं समायास्यन्ति अतुल्य श्रद्धा भावनया। प्रधानमन्त्रिणा स्वकीये लोकार्पण भाषणे श्रीकाशी जीर्णोद्धार कार्यं राष्ट्रनिर्माणाय सांस्कृतिक मान्यता प्रसाराय च समुद्घोष्टम् अति महत्वपूर्णम्। विश्वनाथ धाम का ये पूरा नया परिसर एक भव्य भवन भर नहीं है, ये प्रतीक है हमारे भारत की सनातन संस्कृति का, ये प्रतीक है हमारी आध्यात्मिक आत्मा का, ये प्रतीक है भारत की प्राचीनता का, परंपराओं का, भारत की ऊर्जा का, गतिशीलता का। आस्था संस्कृति सभ्यतायाः परम परिचायिका काशी मंदिराणाम् अस्ति सुविशाला तीर्थमयी दिव्यास्थली, यत्र भवति सप्तर्षीणाम् आरार्तिक्यं हि नित्यम्, यत्र च भवति ब्रह्मचारिणां गार्हस्थानां परिव्राजकानां सन्यासिनां च नित्य तपश्चर्या। सहैव भवति सनातन शास्त्र चर्चा विद्वद्भूषणैः अहर्निशं जागतिक कल्याणाय। निश्चप्रचम् अधुना विलसति काशी स्वकीये नव्ये भव्ये दिव्ये च स्वरूपे। वार्तावल्यै सुनीलः जोशी। शोभनं वृत्तं दिव्यकाश्याः स्वरूपं तु समग्र राष्ट्रेण दृष्टं। प्रायः सर्वे अपि तत्र प्रत्यक्षमेव आत्मानम् उपस्थापयितुं भवन्ति उद्यताः इति अनुभूयते। अथ को नु जानीयात् यत् काशी नगरी तु सर्वविद्या राजधानी, यत्र संस्कृतं स्वयं गंगावत् प्रवहति। आम्, तमेव संस्कृतपरं गंगा प्रवाहं सर्वत्र ये प्रसारयन्ति, ये च भवन्ति अनेकेषां हि प्रेरकाः, ते एव विशेषतः भवन्ति अस्मदीये तृतीया प्रभागे संवादातिथयः। भारतीय साधु परंपराग्रगण्याः, भारतीय शास्त्राणां प्रौढमनीषी, भारतीय वास्तुकलायाः विस्तारकः, भारतीय दर्शनस्य समीक्षकः, भारतीय तत्त्वज्ञानस्य अनुसन्धाता महामहोपाध्यायः आचार्य भद्रेशदास स्वामी वर्यः विश्वस्मिन्नपि विश्वे भ्रमणं विधाय अक्षर पुरुषोत्तम दर्शन संप्रदायस्य अप्रतिम चिन्तनं विश्वव्यापी कर्तुं स्वीय सार्थक भूमिकां निर्वहति। षड्दर्शनाचार्यः असौ प्रस्थानत्रयीमाश्रित्य नवीनतम भाष्यकार रूपेणापि अस्ति प्रख्यातः। भवता बैंकॉक नगरे वैंकूवर नगरे च आयोजिते विगते विश्व संस्कृत सम्मेलनद्वये भारतस्य प्रतिनिधित्वं विधाय स्वामी नारायणाक्षर पुरुषोत्तम सिद्धान्तः विश्वस्मिन्नपि विश्वे प्रतिष्ठापितः। स्वामिनः भूयांसि नमांसि। नमो नमः। स्वामिनः वेदाः उपनिषदश्च भारतस्य एव न अपितु विश्वस्य सर्वश्रेष्ठकृतयः आमन्यन्ते। दुर्भाग्यात् अस्मासु नैके जनाः ज्ञानामृतेन अस्पष्टाः वर्तन्ते। तादृशानां जनानां लाभार्थं भवन्तं ज्ञातुम् इहे यत् वेदेषु निहितं प्रतिपादितं विशिष्टतमं महत्त्वपूर्णं च किमस्ति तत्त्वज्ञानम्। वेदानां वैदिकशास्त्राणां वा मुख्यम् उद्देश्यम् एकमेव, सर्वेषां जीवनं सुखमयं भवेत्। तदर्थमेव वेदेषु उपदेशाः, वेदान्तेषु वैदिकग्रन्थेषु गीतायां यथा अस्माकं जीवने दुःखमस्ति तर्हि दुःखात् कथं निवृत्तिः स्यात् इति वेदादिशास्त्रेषु निहितम्। अस्माकं सुखस्य इच्छा वर्तते
तर्हि सुखप्राप्तिः कथं कर्तव्या इति वैदिकशास्त्रे निरूपितम्। अस्माकं ज्ञानस्य इच्छा वर्तते, अज्ञाननिवारणस्य इच्छा वर्तते। तर्हि किम् अज्ञानं, कथं वा ज्ञानं भवति इति सर्वं वैदिकशास्त्रेषु निरूपितम्। मुण्डके आगच्छति एकः मन्त्रः, ब्रह्मविद्या एव मुख्यं तत्त्वज्ञानं शास्त्राणां। तत्र उक्तमस्ति, येनाक्षरं पुरुषं वेद सत्यं प्रोवाच तां तत्त्वतो ब्रह्मविद्याम्। येन अक्षरम् एवं पुरुषं वेद तत्त्वतो वेद साक्षात् कुर्यात्, तदा ब्रह्मविद्यायाः ज्ञानं भवति। यदा ब्रह्मविद्यायाः ज्ञानं भवति दुःखानि नश्यन्ति, संशयाः नश्यन्ति, तर्हि क्लेशाः छिद्यन्ते। एवं भिद्यते हृदयग्रन्थिः, छिद्यन्ते सर्वसंशयाः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। दृष्टे इत्युक्ते साक्षात्कृते। स्वामिनः अक्षर पुरुषोत्तम दर्शनम् अनुसृत्य उपनिषत्सु श्रीमद्भगवद्गीतायां ब्रह्मसूत्रे च भवता भाष्यं लिखितम्। एतेषाम् अतिविशिष्टग्रन्थानां सर्वाश्चापि विशेषताः अस्मद्दर्शकेभ्यः प्रतिपाद्यताम्। स्वामिनारायण भगवत्पादानाम् उपदेशान् अनुसृत्य प्रस्थानत्रय्याः भाष्यं रचनीयम् इति अस्माकं गुरोः ब्रह्मस्वरूप प्रमुखस्वामी महाराजानाम् इच्छा आसीत्। अतः तैः एव अहम् आदिष्टः एतत् कार्यं भवता कार्यमिति। तदनुसृत्य यदा स्वामिनारायण भगवत्पादानाम् उपदेशाः दृष्टाः, तदनन्तरम् उपनिषदां मन्त्राः दृष्टाः, गीतायाः श्लोकाः, ब्रह्मसूत्राणि, एकं नूतनं दर्शनं तत्र साक्षात्कृतं। यथा उपनिषत्सु इदं दर्शनम् अक्षरपुरुषोत्तमदर्शनम् इत्युच्यते, यथा भगवत् शङ्कराचार्यपादैः स्थापितं दर्शनम् अद्वैतदर्शनम् इत्युच्यते। रामानुजाचार्यैः प्रस्थापितं दर्शनं विशिष्टाद्वैतदर्शनम् इत्युच्यते। मध्वाचार्यैः प्रस्थापितं दर्शनं द्वैतदर्शनम् इत्युच्यते। एवं तत्तदाचार्यैः स्थापितानि दर्शनानि तैः नामभिः प्रसिद्धानि। एवमेव परब्रह्म स्वामिनारायणैः प्रस्थापितं यद्दर्शनं तत् अक्षरपुरुषोत्तमदर्शनम् इत्युच्यते। अष्टमाध्याये अर्जुनस्य प्रश्नः, किं तत् ब्रह्म, आरम्भः एवं भवति अष्टमाध्यायस्य ब्रह्मणि विषये एव। एवं किमर्थं पृष्टम् अर्जुनेन? इतः पूर्वं वारं वारं ब्रह्मशब्दं प्रयुज्य भगवता श्रीकृष्णेन आध्यात्मिक उपदेशः कृतः वर्तते। यथा द्वितीयाध्यायस्य अन्ते अन्तिमे श्लोके यत्र स्थितप्रज्ञस्य उपसंहारः भवति, लक्षणानाम् उपसंहारः, एषा ब्राह्मी स्थितिः पार्थ। ब्राह्मी स्थितिः, ब्रह्मणः इयम् इति ब्राह्मी, प्रथमवारं तत्र ब्रह्मशब्दप्रयोगः। तृतीयाध्याये पञ्चदशतमे श्लोके तस्मात् सर्वगतं ब्रह्मशब्दप्रयोगः। चतुर्थाध्याये एकस्मिन्नेव श्लोके षड्वारं ब्रह्मशब्दप्रयोगः। एवं वा? ब्रह्मार्पणं, ब्रह्महविः, ब्रह्माग्नौ, ब्रह्मणाहुतं, ब्रह्मेव तेन गन्तव्यं, ब्रह्मकर्मसमाधिना। तदनन्तरं पञ्चमाध्याये पश्यामः, तत्र 21तमे श्लोके स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते। षष्ठाध्यायः तत्र योगस्य निरूपणं, योगिनः निरूपणं। तत्रापि योगी कीदृशः? ब्रह्मभूतः, ब्रह्मनिर्वाणमधिगच्छति। एवं तत्र ब्रह्मशब्दप्रयोगः भगवद्गीतायाम् अस्ति। तर्हि उपनिषदि कथं स्वीक्रियते? मुण्डकस्य मुख्यः विषयः ब्रह्मविद्यैव। यथा तत्र प्रथमः मन्त्रः, ब्रह्मा देवानां प्रथमः सम्बभूव, विश्वस्य कर्ता भुवनस्य गोप्ता, स ब्रह्मविद्यां सर्वविद्याप्रतिष्ठाम् अथर्वाय ज्येष्ठपुत्राय प्राह। ब्रह्मविद्यां सर्वविद्याप्रतिष्ठाम्। अयं पुरुषः अर्थात् परमात्मा कीदृशः तत्र निरूपितं मुण्डके। यमना अप्राणः, यमनाः, शुभ्रः,
ह्यक्षरात् परतः परः। स्वामिनः वेदानाम् इयं ज्ञानगङ्गा संस्कृतभाषामाध्यमेन प्रवहन्ती अस्ति, तर्हि स्वाभाविकः अपेक्षा जायते यत् संस्कृतभाषा कतिपयपक्षेषु वा दिव्या स्यात्। भवतः अभिमते किं तस्य वैशिष्ट्यम्? इदानीं भारतवर्षे हिन्दीभाषा अस्ति, कन्नडभाषा अस्ति, गुर्जरभाषा अस्ति, मराठीभाषा अस्ति। एताः भाषाः प्रतिपादयन्ति यत् संस्कृतभाषा लोकभाषा आसीत्। संस्कृत जब बिगड़ती है तो हिंदी बन जाता है। संस्कृतमेव धारा प्रवाहेण हिंदी जातम भारतवर्षे। संस्कृतमेव धारा प्रवाहेण गुर्जर भाषा रूपेण इदानीम् अस्माभिः श्रूयते। अतः तत्र संस्कृतभाषायाः प्रभावः अस्त्येव। तत्र संस्कृतभाषायाम् एतानि सर्वाणि शास्त्राणि इदानीं साम्प्रतं तत्र भवतु अस्माकं लोकभाषारूपेण भिन्नानां भाषाणां प्रयोगः, किन्तु यदि कश्चित् संस्कृतं सम्यक् अध्येति चेत् तस्य बहु लाभः भविष्यति। न केवलं जीवनक्षेत्रे किन्तु विद्याक्षेत्रेपि। यदि कश्चित् वैद्यः भवितुम् इच्छति, आरोग्यक्षेत्रेपि गच्छतु, आयोजनक्षेत्रे मैनेज्मेंट मध्ये गच्छतु, सर्वत्र इयं भाषा उपयोगिनी। महामान्याः अक्षरधाम सन्निभानां दिव्य भव्य नव्य मन्दिराणाम् आधारशिला केषु सिद्धान्तेषु आधारिता अस्ति? कृपया विवेच्यताम्। अक्षरधाम सदृशानि महामन्दिराणि प्रमुखस्वामी महाराजैः विरचितानि। तस्य आधारशिला वैदिक सनातन धर्मः, अस्माकं संस्काराः। तेषां संस्काराणां यथा सम्यक् रक्षा स्यात्, सम्पूर्णस्य समाजस्य सुखं स्यात्, हितं स्यात्, तदर्थम् एव एतादृशानि कार्याणि क्रियन्ते। तस्य आधारत्वम् अस्माकं शास्त्रेषु अस्ति। सर्वेत्र सुखिनः सन्तु, सर्वे सन्तु निरामयाः इति शास्त्राणां भावना। मान्यमान्याः वार्तावल्ये विशिष्टसंवादार्थं समयं प्रदातुम् आभारभारभरितोऽहं वितनोमि कार्तज्ञं। भूरिशः धन्यवादाः नमांसि च। धन्यवादाः, ममापि महान् सन्तोषः आनन्दश्च। धन्यवादाः सर्वेभ्यो, नमो नमः। नमो नमः। अज्ञानतिमिरम् अपाकृत्य ज्ञानमार्गं प्रति प्रेरकाय एतस्मै आचार्याय नमः। नूनं संस्कृतपाठकेभ्यः एतादृशः आचार्यः वाग्देव्याः वर इव एव। आम्, गवेश एते एव संस्कृताध्ययनाय प्रेरकाः भवन्ति। सः एव प्रेरिका भवति अस्माकं संस्कृतगीतानुवादस्पर्धा अपि। एतत्तु 100% सत्यम्। अत्र प्रतिस्पर्धिनः नवशब्दान्वेषणाय मौलिकानुवादप्रेषणाय च यतन्ते। अयि अनुवादकाः भाषाविनोदाय स्पर्धायै च नूतनं गीतं स्मरेयुः एव भवन्तः एतत्। कहीं करती होगी वो मेरा इंतजार, जिसकी तमन्ना में फिरता हूँ बेकरार। कहीं करती होगी वो मेरा इंतजार, जिसकी तमन्ना में फिरता हूँ बेकरार। दर्शकाः एतस्य गीतस्य स्वीयाम् अनुवादपरां प्रविष्टिं प्रेषयितुं निर्धारितः अवधिः तु दिनद्वयाभ्यन्तरे एव समाप्तिम् एति। तदनु अग्रिमे साप्ताहिके अंके गीतानुवादस्पर्धायाः विजेत्री नाम्नः उद्घोषः करिष्यते। दीप्ते संवादक्रमे अर्धहोरावधिकः कालः कदा याति समाप्तिं प्रति इति ज्ञातम् एव न भवति। मित्राणि, अद्य एतस्मिन् अंके एतावदेव। आगामिनि अंके परं पुनरपि नूतनं कथाक्रमम् आदाय आगमिष्यामः वयम् इति तु ध्रुवम्। तावद् अनुज्ञापयन्तु वार्तावलीगणं हि सकलं। नमो नमः। चन्द्रशेखर चन्द्रशेखर
चन्द्रशेखर पाहि मां चन्द्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जिनीकृतपन्नगेश्वरमच्युतानन सायकम् क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् भाललोचनजातपावकदग्धमन्मथ विग्रहम् भस्मदिग्धकलेवरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः